नमो नमः। सुप्रभातं। भवतां सर्वेषां स्वागतम्। अद्य रामायणे बालकाण्डे 48 सर्गः पठ्यते। मङ्गलश्लोकेन आरम्भः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः। ॐ शान्तिः शान्तिः शान्तिः। ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वदानने। सुप्रभाता निशा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठोत्तिष्ठ भद्रं ते गमनाय अभिरोचय। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमान्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। अकर्दममिदं तीर्थं भरद्वाज निशामय रमणीयं प्रसन्नाम्बुसन्मनुष्यमनो यथा मानिषादप्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितम् न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमाम् स्थास्यन्ति गिरयः यावत् सरितश्च महीतले रामायण कथा तावत् लोकेषु प्रचरिष्यति रामस्य च कथा यावत् त्वत्कृता प्रचरिष्यति तावदूर्ध्वमदश्च त्वं मल्लोकेषु निवत्स्यसि सूर्यस्यापि भवेत् सूर्यो यज्ञे रज्ञः प्रभोः प्रभुः श्रिया श्रीश्च भवेदग्र्या कीर्त्या कीर्तिः क्षमा क्षमा दैवतं दैवतानां च भूतानां भूतसत्तमः तस्य के ह्यगुणा देवी वने वाप्यथवा पुरे। गतवर्गे अस्माभिः 47 सर्गः पठितः यत्र इक्ष्वाकुवंशप्रभवः इक्ष्वाकुवंशपरम्परायां कश्चित् राजा सुमतिः इति विशालापुरी यत्र वर्तते यत्र दितेः इन्द्रस्यापि संवादः आसीत् पूर्वं तत्र रामः तं देशं प्राप्तः रामः तेन समागमः भवति सुमतिः रामयोः समागमः भवति। सुमतिश्च विश्वामित्र ग्रन्थि वर्णनम् एवं वयं दृष्टवन्तः। अद्य 48 सर्गः सारांशरूपेण अत्र वर्तते। दृश्यते वा भवद्भिः एतत्? हरि ओम्, दृश्यते वा? अस्तु, किञ्चित् इदानीं सम्यक् प्रायः दृश्यते। अत्र पश्यन्तु, सारांशरूपेण विश्वामित्रं सुमतिः किं पृच्छति? विश्वामित्रं कौ इमौ कुमारौ इति प्रश्नः किल। तदानीम् उत्तरं दशरथपुत्रत्वात् यथा कालं रामलक्ष्मणयोः सुमति कृता परिचर्या वर्णनं सर्वेषां मिथिलां प्रति गमनम् इति सर्वं निवेदयति विश्वामित्र। तस्याः उपवन आश्रमं दृष्ट्वा रामस्य विश्वामित्रं कस्य अयम् आश्रमः इति प्रश्नः भवति रामस्य मार्गे।
मिथिलानगरं प्रति विशालानगरं ते प्राप्तवन्तः किल पूर्वं। 47 सर्गे। इदानीं मिथिलानगरं प्रति जनकमहाराजस्य नगरं तं प्रति यदा गच्छन्ति तदा मार्गमध्ये आश्रमः दृश्यते। कस्य अयम् आश्रमः इति प्रश्नः भवति रामस्य। तत्र पूर्वस्थितगौतमस्य चरित्रवर्णनं विश्वामित्रः करोति। अहल्या दर्शनाय आगतस्य मुनिवेशधर्तुः इन्द्रस्य। इन्द्रः मुनिवेशधरः भवति। तस्य वृत्तान्तः अस्मिन् सर्गे भवति। मुनिवेशेन गच्छतः इन्द्रस्य गौतमग्रन्थिः। इन्द्रस्य अहल्यायाः च उभयोः गौतमशापः तत्सर्वम् अस्मिन् सर्गे भवति। अहल्यायाः रामचरणसंस्पर्शात् मुक्तिः इति शाप उद्धारकथनं। शापस्य कथम् उद्धारणं तरणं कथम् इति अत्र अस्मिन् सर्गे भवति। पुनः 49 सर्गे गौतमशापेन गलितवृषणस्य इन्द्रस्य तत् प्राप्त्यर्थं सर्वदेवनिकटे सम्यक् याचनं, देवेभ्यः इन्द्राय मेषवृषणस्य प्राप्तिः, विश्वामित्रप्रोत्साहितस्य रामस्य आश्रमे प्रवेशः, तेन अहल्यायाः शाप उद्धारः इति अद्य वर्तते। पठामः अग्रे। अत्र प्रश्नः बहु सुन्दरमस्ति। तत् प्रश्नः भवति कौ उभौ इति कुत्र आसीत् तत्? ओ 47 अस्तु। अत्र वर्तते 48 सर्गः सम्यक् अस्ति। इदानीं सुमतिना मेलनं भवति किल विश्वामित्रस्य रामलक्ष्मणयोः। तत्र आरभ्य पठामः। पृष्ट्वा तु कुशलं तत्र परस्परसमागमे कथान्ते सुमतिः वाक्यं व्याजहार महामुनिम्। कुशलं परस्परं समागमे इत्युक्ते मेलने। कस्य मेलने? विश्वामित्रस्य सुमतेः मेलने कुशलं परस्परं पृच्छन्ति किल। मेलनसमये किं पृच्छन्ति? परस्परकुशलं पृच्छन्ति। तत्र पृष्ट्वा कथान्ते सर्वम् इत्युक्ते कुशलम् इत्यादिकम् आदौ यत् यत् भवति तत्सर्वं पृष्ट्वा तदनन्तरं सुमतिः किं वाक्यं वदति? व्याजहार इत्युक्ते उक्तवान् इति एव। किं वदति? व्याहरति इति अस्ति। व्याहरति इत्युक्ते वदति एव। महामुनिं नाम विश्वामित्रं किं वदति इत्युक्ते इमौ कुमारौ भद्रं ते देवततुल्यपराक्रमौ। इत्युक्ते रामलक्ष्मणौ तौ दृष्ट्वा सुमतिः आश्चर्यं प्राप्य पृच्छति कौ इमौ इति पृच्छति। तदेव पश्यन्तु कथं तत् सौन्दर्यमस्ति। पश्यन्तु कीदृशसौन्दर्यमस्ति प्रश्ने इति पश्यन्तु एकवारम्। इमौ कुमारौ भद्रं ते देवतुल्यपराक्रमौ। सामान्यपराक्रमौ न। गज सिंह गति। गति इत्युक्ते गतिः गति इत्युक्ते चलनं चेष्टनं। तत्र किञ्चिदपि इतस्ततः वा यत्र स्थित्वा तत्रैव किञ्चित् चलनं भवति किल शरीरे। तत् सर्वं कथं भवति इत्युक्ते गज इव सिंह वा इति तादृशवीरौ
गजसिंह गति वीरौ शार्दूल वृषभोपमौ, शार्दूल वृषभोपमौ इति। यथा गज यथा सिंह यथा शार्दूल इत्युक्ते दर्प वीर अप्रदर्शनम् इति सर्वं तत्र दृश्यते इति आश्चर्यं। पुनः सौन्दर्यमपि पद्मपत्र विशालाक्षौ, नेत्रौ उभयमपि सुन्दर नेत्रयुक्तौ अपि। पद्मपत्र नाम पुष्पं, तत् सरसि यत् पुष्पं भवति तस्य पत्रस्य विशालं यथा भवति नेत्रं तथा अस्ति। सौन्दर्यमपि अस्ति। पुनः खड्गतूण धनुर्धरौ, खड्गः अपि धरन्, खड्गस्यापि धरणं तयोः। पुनः तूण धनुः एवं। अश्विनौ इव, अश्विनौ इत्युक्ते अति सौन्दर्यरूपिणौ इति। अश्विनौ अपि बहु सुन्दररूपम् अश्विनयोः अपि। रूपेण समुपस्थित यौवनौ, रूपेण अपि कथं भवति, यौवनकाले अपि सौन्दर्यम् अधिकं भवति किल, तदपि समुपस्थित यौवनौ। यदृच्छया गां प्राप्तौ, गाम् इत्युक्ते भूमिः। देवलोकातिव अमरौ, यदा देवलोकात् अमरौ देवौ कदाचित् भूमिं प्राप्नुवन्ति किल कदाचित्, तथा आश्चर्यमेव भवति तस्य। यदृच्छया इत्युक्ते इच्छया स्वेच्छया यदा यत्र कुत्रापि विहारं कुर्वन्ति किल, इत्युक्ते आनन्देन विहारं कुर्वन्ति किल, तत्र कारणं न भवति कदाचित्। किमर्थम् अत्र आगते इत्युक्ते किमपि कारणं न भवति। यत्र कारणं न भवति तत्र यदृच्छया इति भाति, तथा भासते। यदृच्छया इव इति वदति तदर्थं। यदृच्छया इव, यदृच्छया इव गां प्राप्तौ देवलोकात् इव अमरौ कथं पद्भ्यामिह प्राप्तौ इति प्रश्नः। पश्यामि चेत् देवलोकात् भूमिं प्रति आगतवन्तौ इति दृश्यते, परन्तु पादौ तु भूमौ अस्ति, कथं पद्भ्याम् इह प्राप्तौ इति आश्चर्यम्। एतदेव सौन्दर्यमस्ति अत्र। दृष्ट्वा तौ वीरौ रूपेण अप्रतिमौ अश्विनौ इव सुन्दररूपिणौ कथं पद्भ्यां, केवलं पद्भ्याम् अत्र आगतौ, कथम् एतत् आश्चर्यम्, किमर्थमत्र आगतं, किमर्थमत्र आगतौ द्वौ, कस्य वा द्वौ एतौ हे मुने इति पृच्छति। स्पष्टं किल प्रश्नः इति। अत्यन्तं सुन्दरम् अस्ति तत् श्लोकत्रयम्। इमौ कुमारो भद्रं ते देवतुल्यपराक्रमौ, गजसिंहगति वीरौ शार्दूलवृषभोपमौ, पद्मपत्रविशालाक्षौ खड्गतूणधनुर्धरौ, अश्विनौ इव रूपेण समुपस्थित यौवनौ, यदृच्छयैव गां प्राप्तौ देवलोकाद् इव अमरौ, कथं पद्भ्यामिह प्राप्तौ, किमर्थं कस्य वा मुने इति प्रश्नः भवति। भूषयन्तौ अलङ्कृतौ इति। भूषयन्तौ नाम अलङ्कृतौ। इमं देशं कथम् इमं देशं कथम् अलङ्कारयतः रामलक्ष्मणौ इत्युक्ते, यथा चन्द्रसूर्यौ अम्बरं, यथा आकाशम् अलङ्कारयतः चन्द्रसूर्यौ, तथा इमं देशम् उपमानं किमस्ति, यथा आकाशं तथा इमं देशं कौतौ चन्द्रसूर्यौ इव रामलक्ष्मणौ भूषयन्तौ इति सौन्दर्यम् अत्र। भूषयन्तौ इमं देशं चन्द्रसूर्यौ इव अम्बरं परस्परेण सदृशौ। परस्परेण इत्युक्ते रामसदृशः लक्ष्मणः भवति, लक्ष्मणसदृशः रामः भवति। परस्परेण सदृशौ कथं भवति रामः सौन्दर्य, रामस्य सौन्दर्यं लक्ष्मणस्य यथा सौन्दर्यं तथा लक्ष्मणस्य सौन्दर्यं कथं भवति इत्युक्ते यथा रामस्य तथा भवति। परस्परेण सदृशौ प्रमाण इंगित चेष्टितैः
प्रमाण इत्युक्ते यत् प्रमाणं भवति शरीरप्रमाणं तथैव रामस्यापि यथा लक्ष्मणस्य। इङ्गितम् इत्युक्ते हास्यम् अथवा आश्चर्यम् इत्यादि भावप्रकटनं तत्सर्वं मनोभावप्रकटनं सर्वम् इङ्गितं। चेष्टितम् इत्युक्ते चेष्टा, यत् शरीरचेष्टा भवति तत् अपि नाम चलनं, मनश्चलनं, शरीरचलनं चेष्टा। इङ्गितं नाम मनोविकारं, मनसः भावप्रकटनं मुखे भवति तत् इङ्गितचेष्टितैः अपि सदृशं भवति इति आश्चर्यम्। किमर्थं च नरश्रेष्ठौ सम्प्राप्तौ, अत्र किमर्थं नरश्रेष्ठौ सम्प्राप्तौ इति। इदानीं केवलं किमर्थम् अत्र एतौ आगतौ इत्युक्ते तत् सम्यक् नास्ति किल प्रश्नः। एवमेव प्रशंसायुक्तं भवति चेत् तत्र समीचीनं भवति इति रामायणे अस्माकं बहुविधया अस्माकं पाठः भवति। इत्युक्ते प्रश्नकरणे अपि कथं प्रशंसायुक्तेन प्रश्नः भवति इति अस्माकं लाभः अस्ति अत्र। किमर्थं च नरश्रेष्ठौ सम्प्राप्तौ दुर्गमे पथि इत्युक्ते मार्गः, एषः मार्गः दुर्गमः इत्युक्ते सामान्यजनानाम् एतस्मिन् मार्गे आगन्तुं तावत् सुलभं नास्ति। तथापि दुर्गमे पथि कथं प्राप्तौ एतौ इति। वरायुधधरौ, वर इत्युक्ते श्रेष्ठ आयुध, आयुधानामपि श्रेष्ठ आयुधं धृत्वा रामलक्ष्मणौ वीरौ इति पृच्छति। श्रोतुमिच्छामि तत्त्वतः, यथा तथं, तत्त्वतः इत्युक्ते यथा तथा सर्वं श्रोतुमिच्छामि, मम कुतूहलम् इति अस्ति तस्य तद् वचनं श्रुत्वा यथावृत्तं न्यवेदयत्, यथावृत्तं न्यवेदयत्। सद्वृत्तम् इत्युक्ते सत् आचरणं, यदा यथावृत्तम् इत्युक्ते यथा यथा आचरणम् आसीत् रामलक्ष्मणयोः तथा तथा वृत्तं सर्वं पूर्वं यत् यत् आसीत् तत् सर्वं निवेदयति, न्यवेदयत्, निवेदयति स्म। विश्वामित्रवचः श्रुत्वा राजा परमविस्मितः इत्युक्ते तत्र राक्षसवधः, तटाक इत्यादि यज्ञरक्षणं, वीर्यं, तत्सर्वं सामान्यकार्यं नास्ति किल। तत्सर्वं वदति, यदा निवेदयति तत्सर्वं वदति एतौ सामान्यौ न इति यदा अवगच्छति एषः सुमतिः, तदा विश्वामित्रवचः श्रुत्वा राजा परमविस्मितः, सुमतिः राजा। अतिथि परमं प्राप्तौ इति चिन्तयति। हो, परमम् अतिथि प्राप्तौ, अतिथिः अतिथि अतिथयः, पुत्रौ दशरथस्य पुत्रौ तौ अतिथि। तदा पूजयति सुमतिः, तौ पूजयति। पूजयामास विधिवत् सत्कारार्हौ, सत्कार अर्हौ, अर्हौ इत्युक्ते सत्कार समौ, सत्कार, सत्कारं यथा यथा करणीयं तथा तौ उभौ तथा इति। सत्कारार्हौ महाबलौ पूजयति सुमतिः। ततः परमसत्कारं सुमतेः प्राप्य, सुमतेः परमसत्कारं प्राप्य राघवौ उष्य इत्युक्ते उषित्वा तत्र स्थित्वा निशाम् एकां रजनीं तत्र ते निवसतः इति अर्थः। उषित्वा जग्मतुः मिथिलां, ततः गच्छतः मिथिलां नगरं सर्वैः सह अपि। एवमस्ति कथा। किमर्थं तत्र एकां निशां स्थितवन्तः सर्वे इत्युक्ते सुमति कारणात् इति अर्थः। विशालानगरे इक्ष्वाकुपरम्परायां सुमतिः अपि राजा आसीत्, तस्य सत्कारकारणात् तत्र एकां रजनीं तत्र उषित्वा मिथिलानगरं ते गच्छन्ति इति कथा अस्ति।
मिथिलोपवने इदानीं गमनसमये किं भवति मिथिल समीपे उप नाम समीपे मिथिल उपवने तत्र वनं भवति मिथिलानगर समीपे वनं भवति तत्र आश्रमं दृष्ट्वा राघवः हा आश्रमम् एतत् पुराणं दृश्यते किमर्थं निर्जनं दृश्यते इति आश्चर्यं प्राप्नोति रामः आश्रमं पुराणं निर्जनं रम्यमपि अतिसौन्दर्यमपि भवति आश्रमस्य पप्रच्छ मुनिपुङ्गवम् इदम् आश्रमसङ्काशं किं नु इदं मुनिवर्जितं किमर्थं मुनिवर्जितम् अत्र कोऽपि नास्ति किमर्थम् इति अस्ति प्रश्नः आश्रमसङ्काशं दृष्ट्वा तु आश्रमः यथा यथा प्रकाशते भासते तथा दृश्यते परन्तु मुनिवर्जितं मुनयः न सन्ति अत्र कथम् एतत् इति आश्चर्यं श्रोतुमिच्छामि भगवन् पश्यतु अत्र विश्वामित्रस्य कथम् आदररूपेण वदति रामः अपि अत्र अस्ति हे भगवन् इति वदति विश्वामित्रम् इत्युक्ते गुरुः इव यथा कथाः सुमधुराः कथाः वदति किल विश्वामित्रः एवं भगवन् कस्य अयं पूर्वः आश्रमः अयं पूर्वः आश्रमः कस्य इति कस्य इत्युक्ते कस्य मुनेः इति अर्थः अग्रे क्षणम् तच्छ्रुत्वा राघवेण उक्तं वाक्यं वाक्यविशारदः वाक्यकोविदः वाक्यज्ञः वाक्यविशारदः अत्र वाल्मीकिः भवन्तः दृष्टवन्तः पूर्वमपि श्रुतवन्तः यत् यत् वाल्मीकिः वदति तत्र तत्र निगूढम् अर्थं भवति विद्यायुक्तं भवति वाक्यं तस्य इति तादृश तपोबलकारणात् तेषां वचः तथा भवन्ति श्रुत्वा राघवेण उक्तं वाक्यं वाक्यविशारदः इत्युक्ते विश्वामित्रः प्रत्युवाच प्रतिवदति प्रश्नः भवति चेत् प्रतिवचनं भवति प्रत्युवाच महातेज विश्वामित्रः महामुनिः यदा अहं वदामि एतत् ओ हो हो अहं वदामि इति यत्र तत् उत्साहः भवति तत्र हन्त इति पदम् उपयोगं भवति ओ हन्तते कथयिष्यामि इति वदति अस्माकं स्थानभाषेषु अपि आह अब्बा अहम् इदानीं वदामि तत् इति तत् उत्साहः भवति किल यत्र यत्र तादृश उत्साहः भवति हन्त इति पदेन भावप्रकटनं भवति संस्कृतभाषायां तदपि भवन्तः जीवने यदा यदा भवति उत्साहम् आश्चर्ययुक्तं अहं वदामि इति तत्र हन्त कथयिष्यामि इति भवति हन्तते कथयिष्यामि शृणु तत्त्वेन राघव यस्य एतत् आश्रमपदं यस्य एतत् कस्य एतत् आश्रमपदं तत् वदति तत्त्वेन इत्युक्ते यथा तथं याथात्म्यम् इति तत्त्वतः इति वदति इत्युक्ते सर्वं यथा अभवत् पूर्वं तथा सर्वं वदामि इति यस्य एतत् आश्रमपदं शप्तम् आश्रमपदमपि शापः तत्र आश्रमे प्राप्तः इति अस्ति शप्तं कोपात् महात्मनः गौतमस्य गौतमः इति महामुनिः भवति महात्मा भवति तस्य कोपकारणात् पूर्वम् आसीत् आश्रमपदम् एतत् आश्रमपदं शप्तं केन गौतमेन एतद् आश्रमपदं कस्य इत्युक्ते गौतमस्य शप्तं किमर्थम् इत्युक्ते कोपात् नरश्रेष्ठ पूर्वम् आसीत् महात्मनः आश्रमः दिव्यसङ्काशः यथा
समः दिव्यसङ्काशः सुरैरपि सुपूजितः देवैः अपि पूजाम् अत्र पूर्वम् आसीत् स च अत्र तपः आतिष्ठत् अहल्यासहितः पुरा सः इत्युक्ते गौतमः सः किम् आतिष्ठत् इत्युक्ते तपः आतिष्ठत् इत्युक्ते आचरितवान् तपः आचरति स्म इति आतिष्ठत् अहल्यासहितः गौतमः अहल्यासहितः पुरा वर्षपूगानि अनेकानि पूगानि इत्युक्ते समूहानि वर्षसमूहानि अनेकानि राजपुत्र महायशः हे राजपुत्र इत्युक्ते हे श्रीराम सः महायशः तथा तपः कृतवान् तस्य अन्तरं विदित्वा इत्युक्ते मध्ये तपः पुनः तपः तस्मिन् मध्ये किञ्चित् कार्यार्थं यदा गौतमः आश्रमात् बहिः गतवान् तदा विदित्वा तत् ज्ञात्वा सहस्राक्षः शचीपतिः इत्युक्ते इन्द्रः सहस्राक्षः शचीपतिः इत्युक्ते इन्द्रः मुनिवेशधरः भूत्वा अहल्याम् इदमब्रवीत् अहल्यां यदा गौतमः न आसीत् आश्रमे तदा अहल्याम् इदमब्रवीत् ऋतुकालं प्रतीक्षन्ते न अर्तिनः इति सुसमाहिते इति वदति इत्युक्ते अर्तिनः इत्युक्ते कामेन अभितप्तः कामं यस्य भवति ते ऋतुकालं न प्रतीक्षणं कुर्वन्ति शीघ्रमेव कामम् इष्टं भवति इति वदति इन्द्रः सुसमाहिते प्रशंसां कृत्वा अहल्यां संगमं तु इच्छामि त्वया सह इति वदति त्वया सह संगमम् अहम् इच्छामि इति इन्द्रः वदति सुमध्यमे इत्युक्ते सुन्दरी इति प्रशंसां करोति इन्द्रः मुनिवेशं सहस्राक्षं विज्ञाय सा ओ मुनिवेशरूपम् एषः इन्द्रः देवः इति विज्ञाय हे रघुनन्दन हे राम मतिं चकार दुर्मेधा तस्याः अपि दुर्बुद्धि भवति मतिं चकार अंगीकरोति तथा एव सा अपि अंगीकरोति देवराजकुतूहलात् देवराजस्य कौतूहल्यं तस्य उत्साहः आनन्दमपि भवति इति अर्थः अस्ति अथ अब्रवीत् सुरश्रेष्ठं तथा अथ सो तदा अब्रवीत् सुरश्रेष्ठं इत्युक्ते इन्द्रं किं वदति सा अहल्या कृतार्थेन अंतरात्मना इत्युक्ते अत्यन्तं प्रीतियुक्तं सन्तुष्टा भवति सा तयोः मेलनेन इति तदानीं किं वदति इन्द्रम् इत्युक्ते हे सुरश्रेष्ठा कृतार्थास्मि इत्युक्ते यत् कर्तुम् अहम् इच्छामि तत् कृतवती अस्मि महान् मम सन्तोषः अस्ति इति कृतार्था अस्मि हे सुरश्रेष्ठा इदानीं गच्छ शीघ्रम् इति वदति इतः शीघ्रं गच्छ प्रभो हे इन्द्र इदानीम् इतः गच्छतु आत्मानं मां च देवेश सर्वथा रक्ष गौतमात् भयं भवति गौतमात् अहल्यायाः भयं भवति आत्मानम् इत्युक्ते स्वस्य इन्द्रस्यापि रक्षणं करोतु ममापि रक्षणं करोतु इति वदति देवेश सर्वथा सर्वप्रकारेण रक्ष गौतमात् गौतमः आगच्छति शापं ददाति इति वदति अहल्या इन्द्रस्तु प्रहसन् वाक्यम् इन्द्रः किं करोति प्रहसन् स्मयं कृत्वा
वाक्यम् अहल्याम् इदम् अब्रवीत्। अहल्यां वाक्यं वदति। किं वदति? इन्द्रस्तु प्रहसन् वाक्यम् अहल्याम् इदम् अब्रवीत्। शुश्रोणि इत्युक्ते सुन्दरी। परितुष्टोऽस्मि, अतीव अहं सन्तुष्टोऽस्मि इति वदति इन्द्रः। परितुष्टः अस्मि, गमिष्यामि, आम् आं गमिष्यामि इति वदति। यथागतं, यथागतम् अहं गमिष्यामि। एवं संगम्य, एवं अहल्यया संगम्य इन्द्रः तु तदा निश्चक्राम, निष्क्राम्यति। उटजात् इत्युक्ते तत्र आश्रम गृहं भवति किल, तद् उटजम् इति वदन्ति किल। उटजात् ततः निष्क्रामति इति निश्चक्रामो उटजात् ततः। स सम्भ्रमात्, सम्भ्रमः भवति इत्युक्ते किञ्चित् किञ्चित् भयं, किञ्चित् आश्चर्यं, किञ्चित् दुःखम् इत्यादिकं। स सम्भ्रमात्, सम्भ्रमात् त्वरन्, त्वरन् त्वरति किल, त्वरन् राम शङ्कितः गौतमं प्रति। अत्र कश्चित् आगच्छति, कः इति शङ्कितः। गौतम शङ्कितः अपि, इन्द्रः अपि तस्य तस्य दुष्कार्यं दुर्वृत्तिः भवति किल। गौतमं प्रति गौतमं स ददर्श अथ प्रविशन्तं महामुनिं। तदानीमेव गौतमः आश्रमं प्रति प्रविशति। तदानीमेव गौतमः अपि आगच्छति। तदा इन्द्रः पश्यति गौतमं। गौतमं सः इन्द्रः ददर्श अथ प्रविशन्तं महामुनिं। महामुनिः गौतमः तदानीमेव प्रविशति आश्रमम्। देवदानव दुर्धर्षं, देवदानव दुर्धर्षं, कः देवदानव दुर्धर्षः? इन्द्रः। तपोबल समन्वितं तीर्थोदक परिक्लिन्नं। ओ, अत्र देवदानव दुर्धर्षम् इत्युक्ते गौतमः एव। इत्युक्ते दीप्यमानमिव अनलम् इति सः एव गौतमः। महामुनिं तस्यैव इदानीं विशेषणपदम्। अत्र गौतमं इन्द्रः, शङ्कितः इन्द्रः ददर्श, पश्यति। कीदृशं गौतमं पश्यति इत्युक्ते देवैः दानवैः अपि दर्शितुं न शक्यते गौतमः। तादृश तपोबलसमन्वितः इति। तपोबलसमन्वितं तीर्थ उदक परिक्लिन्नं, सर्वदा तीर्थेन उदकेन तपोबलेन परिक्लिन्नं भवति गौतमः। दीप्यमानं, सर्वदा दीप्यमानं भवति। कथं दीप्यमानम् इत्युक्ते इव अनलम्, अग्निः इव सः तपोबलात् भवति इति अस्ति। गृहीत समिधं, हस्ते समित् इत्यादिकं यज्ञकार्यार्थं यथा अग्निप्रज्वलनं समित् कारणेन भवति किल, तत्सर्वं तस्य हस्ते भवति इति अर्थः अस्ति। हस्ते अग्निज्वलनाय समित् गृहीत समिधं। तत्र सकुशं, कुशमपि, कुशाग्रम् इत्यादिकं यज्ञकार्यस्य। मुनिपुङ्गवं दृष्ट्वा सुरपतिः त्रस्तः, त्रस्तः इत्युक्ते भीतः, भयं प्राप्नोति। विषण्णवदनः अभवत्, विषण्णवदनः अभवत्। विषण्णवदनम् इत्युक्ते दुःखितमुखम् अभवत्। अथ दृष्ट्वा सहस्राक्षम् इत्युक्ते इन्द्रम्। अथ दृष्ट्वा सहस्राक्षं मुनिवेशधरं, मुनिः, मुनिवेशधरः कः? इन्द्रः। मुनिः कः? गौतमः। गौतमः मुनिः इन्द्रं मुनिवेशधरं पश्यति। अत्र श्लोके कदाचित् मुनि इति द्विवारं भवति, परन्तु अत्र मुनिः इत्युक्ते गौतमः, अत्र मुनिवेशधरम् इत्युक्ते इन्द्रः। एतत् श्लोकस्य निर्माणसमये कौशल्यमस्ति। अत्रापि पश्यन्तु,
दुर्वृत्तं वृत्तसम्पन्नः वृत्त वृत्त इति द्विवारम् आगच्छति। वृत्तसम्पन्नः इत्युक्ते उत्तम आचरसम्पन्नः गौतमः। दुर्वृत्तः इत्युक्ते दुष्ट आचरणयुक्तः इन्द्रः इति अस्ति। दुर्वृत्तम् एतत् सर्वं दुर्वृत्तं किल। दुर्वृत्तः इन्द्रः इति दुर्वृत्तं वृत्तसम्पन्नः गौतमः। रोषात् इत्युक्ते कोपात् कोपं भवति किल। रोषात् वचनम् अब्रवीत्। किं वचनम् अब्रवीत् रोषात्? मम रूपं समास्थाय मम रूपं धृत्वा कृतवान् असि दुर्मते इति कोपात् वदति। दुर्मते मम रूपं समास्थाय कृतवान् असि अकर्तव्यं यत् न कर्तव्यं तत् कृतवान् भवान्। इदं यस्मात् विफलस्त्वं भविष्यसि इति शापं ददाति। विफलः त्वं भविष्यसि इति इन्द्रं कोपात् शापं वदति। विफलः इत्युक्ते यत्र जनन कार्यं यत् तत् तत्र तस्य अग्रे तादृश सामर्थ्यं न भवति यथा तथा विफलः इति भवति। गौतमेन एव मुक्तस्तु सुरोषेण महात्मना। सुरोषेण इत्युक्ते अत्यन्त कोपेन महात्मना गौतमेन एव मुक्तः। पेततुः वृषणौ भूमौ सहस्राक्षस्य तत्क्षणात् एव यदा शापं दत्तवान् तथा वृषणौ पततः इत्युक्ते वृषणद्वयं पतति भूमौ। वृषणद्वयम् इत्युक्ते टेस्टिकल्स् तस्य तत् शरीरभागे तत् भूमौ पतति। तथा शप्त्वा तथा शापं ददाति गौतमः। तथा शप्त्वा च वै शक्रं भार्यामपि च शप्तवान्। अहल्यामपि शप्तवान् गौतमः। इह इत्युक्ते अत्र आश्रमपदे वर्षसहस्राणि बहूनि निवसिष्यसि इति शापं ददाति अहल्यामपि गौतमः। वातभक्षा वात इत्युक्ते वायु केवलं वायुमेव खादित्वा तपः एव चरति भवति इति। निराहारा आहारमपि न किमपि भवति। तप्यन्ति भृशं भस्मशायिनी। भस्म यथा भवति भवन्तः मेघः इत्यादिकं भवति भस्म इति रूपं भवति किल। तादृशरूपं यत्र अन्ये द्रष्टुं न शक्नुवन्ति किल। तत्र मेघ आच्छादनं भवति चेत् तत्र कः अस्ति मेघस्य अन्ते इति न द्रष्टुं शक्नुमः किल। प्रातःकाले अपि कदाचित् नीवारं तुषारम् इति भवति शीतकाले तदापि भस्मरूपम् इव भवति न द्रष्टुं न शक्यते अन्यं। तथा एव भस्मशायिनी तपन्ति अदृश्या। तथा एव अत्र अदृश्या भवति सा अहल्या। सर्वभूतानाम् आश्रमे अस्मिन् वसिष्यसि। अस्मिन्नेव आश्रमे सर्वभूतानाम् आश्रमे वसिष्यसि इत्युक्ते दीर्घकालं निराहारा वातभक्षा तपः एव करोति। यदा यदा तु एतत् वनं घोरम् इदानीं तस्य कारुण्यमपि भवति। अहल्या तस्यापि शापविमोक्षणं कथम् इति करुणा अपि भवति किल। अतः किं वदति यदा तु एतत् वनं घोरं रामः दशरथात्मजः आगमिष्यति। दुर्धर्षः इत्युक्ते सः अप्रमेयः दुर्धर्षः दर्शयितुं कष्टं रामं दर्शयितुं कष्टम् इत्युक्ते धनुः इत्यादिकं खड्गम् इत्यादिकं भवति किल। तेन किं भवति सर्वेपि दूरं गच्छन्ति दुर्दर्शयितुं न शक्नुवन्ति। ततः दुर्दर्शः इत्युक्ते वीरः। तदा पूता भविष्यसि। पूता इत्युक्ते पुनः पवित्रतां पुनः शुद्धतां भवति
प्राप्स्यसि इति वदति। पुनः पूता भविष्यसि तस्य आतिथ्येन तस्य आतिथ्येन दुर्वृत्ते लोभमोह विवर्जिता तेन कारणेन इत्युक्ते तस्य आतिथ्येन दुर्वृत्ते इत्युक्ते दुष्ट आचरणम् इति कारणात् किञ्चित् तत्र सम्यक् पदं नास्ति एतत् तत् कोपेन वदति किल तदर्थं हे दुर्वृत्ते इति वदति। लोभ मोह विवर्जिता पुनः लोभ मोह विवर्जिता मत्सकाशं मुदायुक्ता पुनः मां भवति मां पुनः मम संकाशं मत्सकाशम् इत्युक्ते मां पुनः प्राप्स्यति इति वदति। मुदायुक्ता पुनः सन्तोषेण युक्ता स्वं वपुः धारयिष्यसि पुनः स्वयं वपुः इदानीं तु भस्मशायिनी वपुः धृत्वा भवती अत्र तपः करोति निराहार इति वदति किल क्षम्यताम् अदृश्य मत्सकाशं पुनः मुदायुक्ता इत्युक्ते सन्तोषेण गौतमं प्रति पुनः आगमिष्यति इति शापं ददाति। एवमुक्त्वा महातेजा गौतमः दुष्टचारिणीं दुर्वृत्ताम् इति अर्थः। दुष्टचारिणी एव दुर्वृत्ताम् सुद्वृत्ताम् इत्युक्ते सुष्ठु उत्तमाचरणयुक्ता। एवमुक्त्वा महातेजा गौतमः महातेजस् शब्दस्य महातेजाः इति भवति एकवचनं गौतमः तत्र विसर्गलोपः भवति। महातेजा गौतमः दुष्टचारिणीम् इमम् आश्रमम् उत्सृज्य सिद्धचारणसेविते हिमवत्शिखरे रम्ये तपस्तेपे महातपाः महातपस् गौतमः महातपाः इति एकवचनं यथा महातेजस् महातेजाः इति एकवचनं। सः गौतमः कुत्र तपः तप्यति शापं दत्वा इत्युक्ते हिमवत् शिखरे सुन्दर प्रदेशे रम्ये सिद्धचारणसेविते सिद्धाः चारणाः अपि सेवन्ते तद्देशं तं देशं यत्र ते सेवन्ते तत्र गत्वा गौतमः तपः करोति इति 48 सर्गः। इदानीम् अग्रे 49 सर्गः अफलः तु। इदानीं तस्य वृषणौ गतौ किल शक्रस्य ततः सः अपलः तु शक्रः देवान् अग्निपुरोगमान् अब्रवीत् त्रस्तनयनः सिद्धगन्धर्वचारणान्। आश्चर्यम् एतदस्ति रामायणे इन्द्रस्य कथा एवं भवति किञ्चित् सूर्यस्य अत्र प्रशंसा भवति यथा वाली सुग्रीव मध्ये अपि तथैव भवति किल सुग्रीवः सूर्य अंशात् भवति किल वाली तु इन्द्र अंशात् भवति तत्रापि सुग्रीवस्य जयं भवति किल भवन्तः जानन्ति किल वालिनः एवं पराजयं भवति परन्तु महाभारते कथमस्ति कथा सूर्यस्य अंशः कर्णः भवति इन्द्रस्य अंशः अर्जुनः भवति। महाभारते इन्द्रस्य प्रशंसा अधिकं भवति सूर्यस्य अपेक्षया रामायणे सूर्यस्य अपेक्षया इन्द्रस्य कथा किञ्चित् एवं भवति। न जाने अहं किमर्थं तथा अस्ति अहं न जाने परन्तु अस्माकं किं देवाः सर्वे अपि अस्माकं तु पूजनीयाः एव किल वयं तु सामान्य मानुषाः एवं कथा किमभवति वयं तत् न स्थापनीयं मनसि सर्वदा भक्तिभावेन एव वर्तितव्यम् अस्माभिः तु एवमस्ति परन्तु कथा अस्ति केवलं वयं शृण्मः। अपलः तु ततः शक्रः देवान् अग्निपुरोगमान् अब्रवीत्। किम् अब्रवीत् शक्रः इन्द्रः देवान् यदा देवाः सर्वे अग्निपुरोगमान् अग्निपुरतः भवति सर्वे देवाः आगच्छन्ति शक्रसमीपे
तदानीं शक्रः किं वदति, अब्रवीत् किं, त्रस्तनयनः, तस्य नयनः भयभीतनयनः भवति इन्द्रस्य। सिद्धगन्धर्वचारणान् सर्वान् किं वदति, मया कुर्वता तपसः विघ्नं। कस्य विघ्नं? तपसः विघ्नं। कस्य तपः? गौतमस्य। गौतमस्य तपसः विघ्नं मया कुर्वता। कस्य तपसः इत्युक्ते महात्मनः गौतमस्य तपः। तस्य तपसः विघ्नं मया कुर्वता क्रोधम् उत्पादितवान् किल। मम कार्यं किम् आसीत्, यथा गौतमस्य क्रोधम् उत्पादयामि तथा कार्यं करोमि इति गतवान्। क्रोधं तत्र गौतमस्य उत्पाद्य मया सुरकार्यम् इदं कृतं किल। देवकार्यम् अस्ति एतत्। किमर्थं तत्र किमपि भवति वयं न जानीमः, किमर्थं तथा कुर्वन्ति देव। यदा यदा कश्चित् जनः तपः करोति चेत् तस्य अग्रे तत् सम्यक् न भविष्यति इति ते जानन्ति कथञ्चित्। एवं कोपं यथा भवति गौतमस्य, तदा कार्यं करोतु इति इन्द्रं प्रेषयन्ति। कदाचित् ते तथा कुर्वन्ति। किमर्थम् इति वयं सामान्यमानुषाः वयं न जानीमः तत्सर्वं। तदर्थं भक्त्या सर्वत्र वयं तत् न मनसि स्थापयामः। क्रोधम् उत्पाद्य हि मया सुरकार्यम् इदं कृतम् इति वदति। अपलः अस्मि। इदानीं शापकारणात् किम् अभवत् मम गतिः, अपलः अस्मि। कृतः तेन क्रोधात् सा च निराकृता। कृतः तेन क्रोधात् किं कृतः, अपलः कृतः अस्मि। केन? गौतमेन क्रोधात्। सा च अहल्या निराकृता इत्युक्ते दूरीकृता अहल्या अपि। शापमोक्षेण महता तपः अस्य अपहृतं मया। एतत् मुख्यमस्ति। इदानीं शापं यदा ददाति गौतमः इत्युक्ते शापमोक्षणं करोति किल। शापं ददाति इत्युक्ते शापमोक्षणं। शापमोक्षेण महता तपः अस्य अपहृतं मया। तपश्शक्तिं सर्वमहम् इदानीम् अपहृतवान् इत्युक्ते निष्कासितवान्। तत् शक्तिं गौतमात् निष्कासितवान्। तदेव कार्यमासीत् इन्द्रस्य, तत् कृतवान् इति वदति। तत् मां सुरवराः सर्वे सर्षिसङ्गाः सचारणाः सुरकार्यकरः अहं किल। तत् माम् इत्युक्ते द्वितीयविभक्ति। भवन्तः सर्वे सुरवराः सर्षिसङ्गाः सचारणाः भवन्तः सर्वे सुरकार्यकरः। अहं तु केवलं देवकार्यनिमित्तं गतवान् किल। सुरकार्यकरः यूयं सर्वे मां पुनः सफलं कर्तुमर्हता इति प्रार्थयति। इदानीम् अहम् अफलः अस्मि शापकारणात्, पुनः मां सफलं कर्तुमर्हता इति वदति इन्द्रः। तदानीं शतक्रतोः इत्युक्ते इन्द्रस्य वचः श्रुत्वा देवाः सा अग्निपुरोगमाः। अग्निना सह, अग्निः पुरतः भवति, सर्वे देवाः तस्य अग्निम् अनुगताः सर्वे। पितृदेवान् प्रेत्य आहुः। उपेत्य, पितृदेवान् उपेत्य इत्युक्ते समीपं गत्वा पितृदेवान् सर्वे समरुद्गणाः देवाः सर्वे अपि तत्र गत्वा वदन्ति। किं वदन्ति? अयं मेषः सवृषणः इति वदति। मेषः इत्युक्ते भवन्तः जानन्ति, मेषः मे मे इति वदति जन्तु। अहं न जाने शीप् वा गोट् वा इति अहं सम्यक् न जानामि। तत्र जन्तुः भवति, तत् मे मे वदति। अयं मेषः सुवृषणः। तस्य मेषस्य टेस्टिकल्स् जेनिटल्स् भवति। इन्द्रस्य तु हृतं किल, शापात् शक्रः
एवं शक्रः हि अवृषणः। सो जन्तुविशेष मेषः, नाम शीप् गोट् इत्यादिकं भवति। इदानीं मेषः तु सवृषणः, शक्रः तु शक्रः हि अवृषणः। इदानीं तस्य जेनिटल्स् इत्यादिकं सर्वं लुप्तं किल, वृषणौ इत्युक्ते तदेव। हि अवृषणः कृतः शापात् शक्रः। इदानीं किं वदन्ति ते, मेषस्य वृषणौ गृह्य शक्राय आशु प्रयच्छत इति। मेषस्य वृषणौ स्वीकृत्य गृह्य शक्राय आशु प्रयच्छत, शक्राय तत्र स्थापयतु शक्रस्य शरीरे इति वदति। अफलस्तु कृतः मेषः, तदानीं किं भवत्, मेषः अपलः कृतः, तदानीं परां तुष्टिं प्रदास्यति भवतां हर्षणार्थं च ये च दास्यन्ति मानवाः। ये मानवाः मेषम् अपलं मेषं प्रदास्यति यज्ञकार्ये वा पूजकार्ये वा, तदानीम् इन्द्रस्यापि हर्षम्, इन्द्रस्यापि प्रीतिः भवति इति अस्माकं पुराणे अस्ति। तत् जन्तु बलिदानं यत्र भवति, इदानीं शक्राय प्रयच्छत। सो इदानीं किम् अभवत्, अथ मेषस्य वृषणौ इत्युक्ते ट्रान्स्प्लान्टेशन् सर्जिकल् तदानीमपि आसीत् इति आश्चर्यम् अत्र। भवतां हर्षणार्थं च ये च दास्यन्ति मानवाः अक्षयं हि फलं तेषां यूयं दास्यत पुष्कलम् इति। इदानीं फलं सफलः भवति इन्द्रः, अक्षयं कदापि पुनः तथा न भवति इति एवमस्ति कथा। अक्षयं हि फलं तेषां यूयं, ये मानवाः इदानीं प्रदास्यन्ति परां तुष्टिं भवति इन्द्राय। ये मानवाः पूजां कृत्वा इन्द्रस्य जन्तुबलिं कुर्वन्ति, तदा इन्द्रः तुष्टिः भवति इति कथा अस्ति। अक्षयं हि फलं तेषां, तेषां मानवानामपि अक्षयं फलं तेषामपि भवति इति अस्ति। यूयं दास्यत पुष्कलम् इति पितृदेवान् वदति। अग्नेस्तु वचनं श्रुत्वा पितृदेवाः समागताः इत्युक्ते मिलिताः पितृदेवाः, उत्पाट्य मेषवृषणौ, उत्पाट्य इत्युक्ते तत्र मेषस्य वृषणौ उत्पाट्य इत्युक्ते सर्जिकल् एक्स्ट्राक्षन्, सहस्राक्षे न्यवेशयन्, सहस्राक्षे इत्युक्ते इन्द्रे, न्यवेशयन् निवेशनम् इत्युक्ते तत्र स्थापयन्ति, तथा यथा सर्जिकल् भवति तथा कृत्वा। तदा प्रभृति काकुत्स्थः पितृदेवाः समागताः, तदा प्रभृति इत्युक्ते तदा आरभ्य काकुत्स्थः पितृदेवाः समागताः, अफलान् भुञ्जते मेषान्, यत्र यत्र अफलमेषाः भवन्ति पितृदेवाः अपि तत्र ते भुञ्जते इत्युक्ते खादन्ति। तादृश जन्तु बलिदानं यज्ञकार्ये तत् कृत्वा ते खादन्ति इति अस्ति। भुञ्जते मेषान् फलैः तेषाम् अयोजयन्, तेन फलम् इत्युक्ते जनन इत्यादिकं परम्परा इत्यादिकं भवति। पितृदेवानां तदेव किल, जननम् इत्यादिकमेव इच्छन्ति। इन्द्रस्तु मेषवृषणस्तदा प्रभृति राघवः, तदा प्रभृति इन्द्रस्य नाम मेषवृषणः इति अपि नाम अस्ति इन्द्रस्य इति कथा। इन्द्रस्तु मेषवृषणः तदा प्रभृति राघव, गौतमस्य प्रभावेन तपसा च महात्मनः, महात्मनः गौतमस्य तपसा प्रभावेन एवम् आसीत् कथा इति यथा तथं वदति विश्वामित्रः। इत्युक्ते यत् भवति तत् भवति, तस्य किं कार्यं, सत्यमेव वदति किल, तदेव। विश्वामित्रवचः श्रुत्वा राघवः सह लक्ष्मणः विश्वामित्रं पुरस्कृत्य आश्रमम् तत् आगच्छ, क्षम्यताम्,
तदागच्छ महातेज। तत् इत्युक्ते तत् आश्रमं यत् वृत्तम् अत्र अभवत् एतत् सर्वम् अहल्या गौतम शापमित्यादिकम् अभवत्। तत् आश्रममेतत् आगच्छ महातेज। आश्रमं पुण्यकर्मणः। पुण्यकर्मणः इत्युक्ते गौतमः एव पुण्यकर्मा। पुण्यकर्मा इत्युक्ते आत्मा शब्दवत्, आत्मन् शब्दवत् पुण्यकर्मा। षष्ठी विभक्ति आत्मनः पुण्यकर्मणः इत्युक्ते गौतमस्य आश्रमम् आगच्छ इति वदति विश्वामित्रः। तारय, तरणं शापात् तारय एनां महाभागाम् अहल्यां देवरूपिणीम् इत्युक्ते अत्यन्त देवरूपिणीं महाभागाम् अहल्यां तारय एनाम् इति वदति। विश्वामित्रवच श्रुत्वा राघवः सह लक्ष्मणः विश्वामित्रं पुरस्कृत्य, विश्वामित्र अग्रे गच्छति तदेव पुरस्कृत्य इत्युक्ते अग्रे विश्वामित्र रामलक्ष्मणः पुरतः तत्र गच्छन्ति। आश्रमं प्रविवेश ददर्श पश्यति च महाभागां तपसा द्योतितप्रभां। तपसा अत्यन्तं प्रकाशते सा अहल्या इति प्रभां कान्तियुक्तां। लोकैः अपि समागम्य दुर्निरीक्ष्यां। लोकैः अपि अत्र आगच्छन्ति चेत् द्रष्टुं न शक्नुवन्ति। किमर्थं? तथा प्रकाशमाना अस्ति सा तपसा इति। सुरा असुरैः अपि दुर्निरीक्ष्यं। लोकैः अपि सुर असुरैः अपि द्रष्टुं न शक्यते अहल्या तादृश दीप्यमाना सा इति। प्रयत्नात् निर्भितां धात्रा दिव्यां मायामयीम् इव। धात्रा दिव्यां मायामयीम् इव धूमेन अभिपरितांगीं दीप्ताम् अग्निशिखाम् इव इति अस्ति। दीप्ताम् अग्निशिखाम् इव इति किल एवमस्ति, कथा अस्ति। दीप्ताम् अग्निशिखाम् इत्युक्ते दीर्घकाले तपः यदा भवति तदा तथैव भवति इति अस्ति। इत्युक्ते अत्र प्रयत्नात् निर्मितां धात्रा इत्युक्ते अत्यन्तं सौन्दर्यम् इति अस्ति। धात्रा इत्युक्ते ब्रह्म, धाता इत्युक्ते ब्रह्म। ब्रह्मा यदा निर्माणं करोति, यदि प्रयत्नात् करोति चेत् अतीव सौन्दर्यं दिव्यं रूपं भवति किल, तदेव अत्र अस्ति। प्रयत्नात् निर्मितां धात्रा दिव्यां दिव्यरूपा सा अहल्या इति अर्थः अस्ति। मायामयीमिव धूमेन अभिपरीतांगीं। धूमेन अभिपरीतांगीम् इत्युक्ते यथा धूमः आवरणं करोति तदा भस्मशायिनी रूपमपि वदति किल गौतमः, तदा धूमस्य अन्ते किं भवति? अग्निः भवति किल। दीप्ताम् अग्निशिखाम् इव सा अहल्या। रामः पश्यति अहल्यां। स तुषारावृतां। तुषार आवृताम्। इदानीं शीतकाले प्रातःकाले मेघः भूमौ स्पृशति चेत्, वाहनं वा मनुष्यः चलति चेत् अग्रे किम् अस्ति द्रष्टुं न शक्नोति किल। इत्युक्ते कदाचित् योजनं दूरमपि अग्रे किमस्ति न द्रष्टुं शक्यते, कदाचित् किञ्चित् दूरमपि द्रष्टुं न शक्यते किल। तदा तुषारावृतां भवति। सा अभ्राम्, अभ्र इत्युक्ते मेघः। सा इदानीम् अहल्या स तुषार आवृतां भवति। तुषारेण सह इति स तुषारा इति भवति सा। तेन तुषारेण सह आवृता अहल्या इति स तुषारावृतां। सा भ्रां मेघेन सह यथा आवृतं भवति सा
पूर्णचंद्र प्रभाम इव, यथा अग्नि अन्ते भवति चेत् मेघः आवरणं करोति चेत् तदा पूर्णचन्द्रः इव दृश्यते किल, तादृशरूपं रामः पश्यति इति अर्थः। पूर्णचन्द्रप्रभामिव मध्ये अम्बसः दुरादर्शां, दुरादर्शाम् इत्युक्ते अतीव बलसम्पन्नां सा इति, तपोबलसम्पन्ना सा, दीप्तां सूर्यप्रभाम् इव, मेघस्य अन्ते सूर्यः कदाचित् भवति चेत् पूर्णचन्द्रः इव भवति किल सूर्यः अपि। तदेव अत्र सुन्दरवर्णनमस्ति अत्र। सतुषारावृतां साभ्रां, सूर्यः अपि पूर्णचन्द्रमिव दृश्यते। अम्बसः मध्ये इत्युक्ते जलमेघ मध्ये, तथा दीप्तां सूर्यमिव सा दृश्यते। सा हि गौतम वाक्येन दुर्निरीक्ष्या बभूव, गौतमशापात् दुर्निरीक्ष्या बभूव, सामान्यजनैः द्रष्टुं न शक्यते इति अर्थः। त्रयाणामपि लोकानां यावत् रामस्य दर्शनं शापस्य अन्तम् उपागम्य तेषां दर्शनमागता इति अस्ति। अत्रापि त्रयाणामपि लोकानां दुर्निरीक्ष्या सा, इत्युक्ते त्रयाणामपि लोकानामपि शापस्य अन्तम् उपागम्य, शापस्य अन्तं प्राप्नोति सा अहल्या इति। तेषां दर्शनम् आगता, राघवौ तदा तस्याः पादौ जग्रत्, अत्र वर्तते, राघवौ तु तदा तस्याः पादौ जग्रतुः मुदा इति, जग्रहतुः मुदा इति अस्ति। इत्युक्ते गृह्णाति पदस्य एव जगृहुतुः इति अस्ति। इत्युक्ते रामः अपि पादौ, अहल्यायाः पादौ स्पृशति, लक्ष्मणः अपि अहल्यायाः पादौ स्पृशति, इत्युक्ते नमस्कारं, तथा पादनमस्कारं तौ राघवौ तु तदा तस्याः पादौ जगृहुतुः इत्युक्ते तत्र स्पृशति, पादं स्पृशति रामः इति अर्थः। स्मरन्ति गौतमवचः प्रतिजग्राह साहितौ, सा स्मरति, इदानीं गौतमवचनं स्मरति, सा गौतमवचः स्मरन्ती तौ प्रतिजग्राह, इत्युक्ते गौरवेण आह्वानमपि सा करोति इति अर्थः। सुसमाहिता इत्युक्ते सावधानचित्तेन सा भवति। इदानीं किं करोति, पाद्यं पूजां करोति सा। प्रतिजग्राह काकुत्स्थः विधिदृष्टेन कर्म, प्रतिजग्राह साहितौ पाद्यम् अर्घ्यं तथा आतिथ्यं चकार, चकार इत्युक्ते करोति। सुसमाहिता, सुसमाहिता इत्युक्ते उत्तम सावधानचित्तं, मनः अपि यदा पूजा समये सावधानचित्तं भवति किल, एकाग्रचित्ता भवति पूजकार्ये, तथा समाहिता इन्द्रियनिग्रहम् इत्यादिकं भवति इति अर्थः अस्ति अत्र। इन्द्रियमनोनिग्रहं सर्वं कृत्वा पूजां यथा करोति सा तथा पाद्यम् अर्घ्यं यथातिथ्यं चकार सुसमाहिता। प्रतिजग्राह काकुत्स्थः विधिदृश्येन कर्मणा, अङ्गीकरोति तत् पूजां काकुत्स्थः अपि, विधिदृष्टेन इत्युक्ते शास्त्रदृष्टेन कर्मणा, इत्युक्ते यथेष्टं न, शास्त्रं यत् वदति तथा करोति चेत् तत्र दोषः न भवति इति कारणात् शास्त्रदृष्टेन कर्मणा। तदानीम् अतीव आनन्ददायकः विषयः तत्। पुष्पवृष्टिः महती आसीत्, पुष्पवृष्टिः महती आसीत् देवदुन्दुभिनिस्वनैः, देवदुन्दुभिनिस्वनैः, तत्र वाद्यं देववाद्यस्वनं ध्वनिः श्रूयते, पुनः सौन्दर्यमपि दृश्यते। किमर्थं, पुष्पवृष्टिः महती आसीत्,
देवदुन्दुभिस्निस्वनैः गन्धर्वाप्सरसां चैव महान् आसीत् समुत्सवः। यत्र यत्र शुद्धतां पवित्रतां तत् भवति तत्र तत्र एवं भवति। महान् आसीत् उत्सवः समुत्सवः। साधु साध्विति देवाः ताम् अहल्यां समपूजयन्। उत्तमोत्तममेतत् इति अहल्यामपि देवाः समपूजयन्। तपोबलविशुद्धाङ्गी, तपोबलेन विशुद्धा भवति किल सा, इत्युक्ते अत्यन्तं शुद्धं भवति सा। अङ्गी इत्युक्ते शरीरमपि, शरीरं सर्वं तस्य तपोबलेन अत्यन्तं शुद्धं भवति इति कारणात् अहल्यां ते सर्वे अपि साधु साधु इति सम् अपूजयन्। गौतमस्य पुनः सा वशानुगां, पुनः गौतमेन सह मेलनं भूत्वा गौतमस्य वशे गच्छति सा इति। गौतमोऽपि महातेजा अहल्या सहितः सुखी इति भवति। अहल्या सहितः सुखी भवति इति गौतम। अत्र सुखी पुंलिङ्गरूपं सुखिन् शब्दस्य सुखी स्त्रीलिङ्गरूपं सुखिनी। गौतमः सुखी इति। अतएव सर्वे जनाः सुखिनः भवन्तु इति वदन्ति। सुखी पदस्य एव बहुवचनं सुखिनः। एवं रामं सम्पूज्य विधिवत् तपः तप्यति महातपाः। कः? गौतमः। रामं सम्पूज्य विधिवत् तपस्यते। रामोऽपि परमां पूजां गौतमस्य महामुनेः। रामोऽपि गौतमस्य परमां पूजां करोति। सकाशात् विधिवत् प्राप्य जगाम मिथिलां ततः। अहल्या शाप विमोचनं कथा एतत्। सकाशात् विधिवत् प्राप्य जगाम मिथिलां ततः। एवम् अस्ति कथा। इत्युक्ते इदानीं मुनेः महामुनेः सकाशम् इत्युक्ते मम महामुनेः समीपम् इति अर्थः किल। गौतमस्य महामुनेः सकाशम् इत्युक्ते तस्य समीपं। तस्य समीपात् विधिवत् मिथिलां गच्छति इति अर्थः। इत्युक्ते इतः गौतमस्य महामुनेः समीपात् मिथिलां गच्छति रामोऽपि इति अर्थः। परमां पूजां कृत्वा ततः मिथिलां गच्छति। एवं आश्रमात् मिथिलां पुनः विशालपुरी नगरं नगरतः मिथिलां सर्वे अपि गच्छन्ति स्म। मार्गमध्ये आश्रमं ते पश्यन्ति। एवम् इदानीम् अग्रे जनकमहाराजस्य मिथिलानगरीं प्रति तेषां प्रयाणं। 50 सर्गः 50। ततः प्रागुत्तरां गत्वा रामः सौमित्रिणा सह विश्वामित्रं पुरस्कृत्य यज्ञवाटम् उपागमत्। प्रागुत्तराम् इत्युक्ते नार्त् ईस्ट्। प्राक् इत्युक्ते ईस्ट् प्राची दिशि, उत्तरा इत्युक्ते नार्त्, प्रागुत्तरा इत्युक्ते ईशान्य दिशि। एकक्षणं। ततः प्रागुत्तरां गत्वा रामः सौमित्रिणा सह विश्वामित्रं पुरस्कृत्य यज्ञवाटम् उपागमत्। यज्ञवाटं यज्ञस्थलं भवति किल, यज्ञस्थानं। यज्ञवाटं सौमित्रिणा सह रामः तत्र विश्वामित्रं पुरस्कृत्य लक्ष्मणेन सह रामः यज्ञवाटम् उपागमत्। उपगच्छति इत्युक्ते तत्र यज्ञस्थलसमीपं गच्छति इत्युक्ते मिथिलानगरं प्राप्तवन्तः इति अर्थः अस्ति। रामस्तु मुनिशार्दूलम् उवाच सः लक्ष्मणः।
रामः किं वदति मुनिशार्दूलं सः लक्ष्मणः लक्ष्मणेन सह रामः विश्वामित्रं मुनिशार्दूलं किं वदति इत्युक्ते यज्ञसमृद्धिः साध्वी इति वदति। ओह अति उत्तमम् अस्ति किल अत्र यज्ञसमृद्धिः इत्युक्ते यज्ञसम्भाराः यज्ञसामग्री यज्ञार्थं जनाः आकुलं सर्वमिति बहु सम्यक् अस्ति किल इति यदा वयमपि दृष्ट्वा वदामः किल तदेव तदेव वदति। अत्रापि बहु सुन्दरमस्ति तत् भावप्रकटनं। साध्वी खलु यज्ञसमृद्धिः हि इत्युक्ते अत्र खलु इति अपि अर्थः भवति अत्र हि इति साध्वी यज्ञसमृद्धिः हि जनकस्य महात्मनः जनकस्य इत्युक्ते यथा एतत् यज्ञसामग्रीं यज्ञसमृद्धिं दृष्ट्वा एव वक्तुं शक्यते एषः राजः भक्तिमान् इति वक्तुं शक्यते तत्र तद्दृष्ट्वा तदेव अत्र सम्यक् अस्ति तत् इति दृष्ट्वा एव जानाति रामः। साध्वी यज्ञसमृद्धिः जनकस्य महात्मनः इति तस्य अन्तरङ्गे प्रशंसा भवति जनकस्य मिथिलानगरस्य इति अर्थः अस्ति। रामस्य अपि यदा सन्तुष्टः भवति तदा किम् अर्थः कः सर्वं कार्यं सम्यक् अत्र कृतम् इत्येव अर्थः अस्ति। इत्युक्ते भगवान् किल स्वयं भगवान् रामः। बहून् इह सहस्राणि नानादेशनिवासिनां ब्राह्मणानां महाभाग वेदाध्ययनशालिनां ऋषिवाटाश्च दृश्यन्ते शकटीशतसङ्कुलाः इति दिशो विधीयतां ब्रह्मन् यत्र वत्स्यामहे वयम्। बहूनि सहस्राणि अत्र ब्राह्मणानां वेद अध्ययनशालिनां हे महाभागा हे विश्वामित्र अत्र बहूनि सहस्राणि एतेषां जनानां संख्या अत्र दृश्यते इति रामः वदति। नानादेशनिवासिनाम् अत्र आगमनम् अस्ति किल। ऋषिवाटाश्च दृश्यन्ते अत्र यत्र ते निवासं कुर्वन्ति वासं कुर्वन्ति देशाः प्रदेशाः गृहाणि सर्वाणि वाटाः वीथयः सर्वमत्र दृश्यन्ते इति वदति। पुनः शकटीशतसङ्कुलाः इत्युक्ते शकटम् इत्युक्ते बण्डि गाडि वाहनं यत्र इदानीं अस्माकं मन्दिरे अपि एतत् बृहत् यज्ञकार्यं भवति चेत् उत्सवः भवति चेत् तत्रापि पार्किङ्ग् लाट् कथं भवति शकटीशतसङ्कुलाः भवति किल। तद्दृष्ट्वा एव वयं वक्तुं शक्नुमः ओ अत्र अन्ते कति जनाः भवन्ति अन्ते इति वयं शकटीशतसङ्कुलं दृष्ट्वा एव वक्तुं शक्नुमः किल। तदेव अत्र वाल्मीकेः वैशिष्ट्यम् अस्ति। वाल्मीकि कथं वर्णयति क्रमशः अस्मान् कथा मध्यमे इत्युक्ते दृश्यं सर्वम् अस्माकं पुरतः यथा भवति तथा वर्णनं करोति वाल्मीकि। बहु आश्चर्यं तस्य कथं सः कथां श्रावयति वाल्मीकि। ऋषिवाटाश्च दृश्यन्ते शकटीशतसङ्कुलाः देशः विधीयतां ब्रह्मन् यत्र वत्स्यामहे वयम्। हे भगवान् विश्वामित्र भवान् वदतु कुत्र वयं वत्स्यामः इत्युक्ते देशः विधीयतां भवान् यत्र अस्माकं वासः अस्ति अत्र स्थास्यामः इति वदति तत्र वयं यत्र भवान् वदति तत्र वयं स्थास्यामः भवान् कृपया वदतु इति। रामस्य वचनं श्रुत्वा विश्वामित्रः महामुनिः निवासमकरोत् देशे विविक्ते इत्युक्ते यत्र अत्यन्तं सङ्कुलं न भवति किञ्चित् प्रशान्त यत्र भवति तत्र
विश्वामित्रः महामुनिः निवासम् अकरोत्। कस्मिन् देशे? यत्र विविक्तम् इत्युक्ते यत्र जनसङ्कुलम् अत्यन्तं जनसङ्कुलं न भवति इति अर्थः। विविक्तदेशे इत्युक्ते यत्र किञ्चित् प्रशान्तता भवति इति अर्थः। पुनः तत्र सलिलान्विते, तत्र जलयुक्तं देशमपि भवति। यदा यदा जलम् आवश्यकं भवति तत्र जलं सम्यक् प्रभूतं जलं तत्र भवति इति अर्थः। विश्वामित्रम् अनुप्राप्तं श्रुत्वा नृपवरः तदा। नृपवरः इत्युक्ते राजश्रेष्ठः। नृपः इत्युक्ते राजा, वरः इत्युक्ते श्रेष्ठः। कः राजश्रेष्ठः? स्वयं जनकमहाराजः एव। विश्वामित्रम् अनुप्राप्तं श्रुत्वा, ओ मम देशम् अनुप्राप्तः इत्युक्ते अत्र क्त प्रत्ययः गत्यर्थक। अनुप्राप्तः इत्युक्ते मिथिलानगरम् अनुप्राप्तः विश्वामित्रः। तत्पदस्य द्वितीयविभक्ति विश्वामित्रम् अनुप्राप्तं श्रुत्वा नृपवरः तदा शतानन्दं पुरस्कृत्य। शतानन्दः कः? पुरोहितः। पुरोहितः तं पुरस्कृत्य इत्युक्ते अग्रे पुरोहितः भवति। तेषां भक्तिः पश्यन्तु। राजा स्वयमेव अहं मुख्यम् इति न गच्छति। पूर्वं पुरोहितः एव मुख्यम् इति अग्रे पुरोहितं स्थाप्य ते महाराजा विनयम् अस्ति तत्। केचन किं कुर्वन्ति? गर्वेण मदेन अहमेव मुख्यम् इति अग्रे गच्छन्ति। तथा न करोति एषः। शतानन्दं पुरस्कृत्य पुरोहितम् अनिन्दितः इत्युक्ते सः विशुद्धात्मा अनिन्दितः पुरोहितः उत्तमजनः शतानन्दः इति। ऋत्विजः अपि मम अपि शतानन्दः यत् वदति तत् मम अपि अत्यन्तम् इष्टमस्ति। मम अपि कथा इत्युक्ते सः वदति। ऋत्विक् पदस्य बहुवचनं ऋत्विजः अपि महात्मानः तु अर्घ्यम् आदाय सत्वरं प्रत्युज्जगाम प्रत्युद्गच्छन्ति ऋत्विजः अपि अर्घ्यम् इत्यादि पूजां कर्तुं सत्कारं सहसा इत्युक्ते झटिति तत्कालं विनयेन समन्वितः ते सर्वे यदा पूजां कुर्वन्ति तथा कथं विनयेन ते कुर्वन्ति। युक्तः समन्वितः इत्युक्ते युक्तः विनयेन युक्तः सर्वे अपि। एतत् पठनेन अस्माकं जीवने अपि कथम् अस्माकं सुवृत्तप्रवर्तनम् एतत् सर्वम् आगच्छति रामायणपठने। विश्वामित्राय धर्मेण ददौ धर्मपुरस्कृतं प्रतिगृह्यतु तां पूजां जनकस्य महात्मनः। विश्वामित्राय धर्मेण ददौ धर्मपुरस्कृतम्। एवं पुरोहितः तत्र पूजां परस्परं पूजां कुर्वन्ति। जनकमहाराज विश्वामित्रस्य पूजां करोति, विश्वामित्रः तां पूजां जनकस्य पूजां प्रतिगृह्य इत्युक्ते अङ्गीकृत्य सर्वं यथा शास्त्रं तत्सर्वं। विश्वामित्रः सामान्यः नास्ति। सः अतीव तस्य प्रभावः अतीव। तदेव इदानीम् अग्रे शतानन्दः वदति। तद् बहु सुन्दरम् अस्ति तत् वृत्तम्। इत्युक्ते 51 सर्गे यत् शतानन्दः वदति इत्युक्ते रामायणे अपि वसिष्ठविश्वामित्रसंवादम् अस्ति, युद्धम् अस्ति। महाभारते अपि अस्ति। उभयत्रापि एतत् पुराणश्रवणेन तत्रापि फलश्रुतिः अस्ति, पुण्यफलम् अस्ति। अग्रिमवर्गे तत् कथा भवति अस्माकम्। इदानीं तत् पूर्वमस्ति तत् सर्वं। पूजा प्रतिगृह्यतु तां पूजां जनकस्य महात्मनः। अग्रे पप्रच्छ इत्युक्ते पृच्छति स्म, परिपृच्छति। कुशलं राज्ञः इत्युक्ते महाराजस्य कुशलं पृच्छति विश्वामित्रः। यज्ञस्य च निरामयं, यज्ञं कार्यं सर्वं सम्यक् अस्ति वा?
भवतः आरोग्यं सम्यक् अस्ति वा, सर्वं कुशलं वा इति विश्वामित्रः पृच्छति। किमर्थं पृच्छति चेत् यत्र कुत्रापि सम्यक् नास्ति चेत् सहायं कर्तुं शक्नोति विश्वामित्रः, सः सामान्यः नास्ति, तदर्थमेव पृच्छन्ति ते। यदि किमपि सम्यक् नास्ति चेत् अहं साहाय्यं कर्तुं शक्नोमि इति एव अर्थः अस्ति। सतांश्च अथ मुनीन् पृष्ट्वा सोपाध्याय पुरोधसः, उपाध्यायं पुरस्कृत्य मुनयः सर्वे भवन्ति किल, तान् अपि सर्वान् पृच्छति कुशलं। यथार्हं ऋषिभिः सर्वैः समागच्छति इत्युक्ते मिलति इति अर्थः अस्ति। अत्र गच्छति इत्युक्ते भिन्नः अर्थः, परन्तु उपसर्गयोजनेन आगच्छति इत्युक्ते भिन्नः अर्थः। सम् आ इति उपसर्गद्वयं योजयति चेत् तत्र अर्थं किं भवति, समागच्छति इत्युक्ते मिलति इति अर्थः भवति। यथार्हं ऋषिभिः सर्वैः मिलति, प्रहृष्टवत्, सन्तोषेण मिलन्ति इति अर्थः परस्परम्। अथ राजा मुनिश्रेष्ठम्, अथ एव समागच्छति इत्युक्ते मिलति इति कारणात् समागमः इत्युक्ते मेलनम् इति भवति अर्थः। अथ राजा मुनिश्रेष्ठं कृताञ्जलिः अभाषत, आसने किं वदति राजा, अत्रापि बहु सुन्दरम् अस्ति। अत्रापि राजा किं वदति, मुनिश्रेष्ठं कृताञ्जलिः किल, कृताञ्जलिः इत्युक्ते अञ्जलि पुटं हस्तद्वयं योजयति, योजनम् इत्युक्ते अञ्जलि, योजनमेव अञ्जलिः। कृताञ्जलिः अभाषत, किं वदति पश्यन्तु, वाल्मीकिः अपि अत्र इदानीम् आश्चर्यम् अस्ति, वाल्मीकिः अपि वर्णनमस्ति। आसने भगवन् आस्ताम् इति वदति। सः एभिः मुनिपुङ्गवैः जनकस्य वचः श्रुत्वा निशसाद, महामुनिः निशीदति, निशीदति इत्युक्ते उपविशति, सद् धातुः भवति अत्र, प्रसीदति, निशीदति, अवसीदति इति सद् धातोः निशीदति इत्युक्ते उपविशति। जनकस्य वचः श्रुत्वा महामुनिः उपविशति। किं वदति, आसने आस्ताम्, आस्ताम् इत्युक्ते उपविश्यताम्, आसने इति वदति। पुरोदाः पुरोदाः ऋत्विजश्च, राजा इत्युक्ते शतानन्दः, ऋत्विजः, राजा च सुहृन् सह मन्त्रिभिः सह आसनेषु यथा न्यायम् उपविष्टाः समन्ततः। सर्वे अपि पश्यन्तु, आसने उपविशतु इति सत्कारवचनं सुन्दरं पश्यतु। सर्वे अपि समन्ततः इत्युक्ते सर्वतः उपविष्टाः सर्वे। दृष्ट्वा स नृपतिः तत्र विश्वामित्रम् अथाब्रवीत्, दृष्ट्वा नृपतिः ते राजा जनकः किं वदति विश्वामित्रं, अद्य यज्ञसमृद्धिः मे सफला देवतैः कृता, इत्युक्ते भवान् आगच्छति चेत् मम यज्ञ साफल्यमेव चिन्तयतु इति, मम भाग्यम् एतत् इति वदति। कदा वदति पश्यन्तु, यदा सर्वे सत्कारं परस्परं कृत्वा, यथा सर्वे अपि उपविष्टाः समन्ततः इति। पश्यन्तु कियत् सुन्दरवर्णनमस्ति एतत्। आसनेषु सर्वे उपविष्टाः। अद्य यज्ञसमृद्धिः मे सफला देवतैः कृता, देवतैः अपि यज्ञैः सफला कृता, तदानीमेव भवान् आगच्छति किल इति अर्थः अस्ति। नो चेत् भवान् कुत्र आगच्छति, भवान् यत्र अत्यन्तं विशुद्धं भवति, यज्ञकार्यं भवति, तत्र एव गच्छति किल इति अर्थः अस्ति। दृष्ट्वा तु नृपतिः तत्र विश्वामित्रमथ अब्रवीत्, अद्य यज्ञसमृद्धिः मे सफला देवतैः कृता, अद्य यज्ञफलं प्राप्तं भगवत् दर्शनात् मया, इत्युक्ते तव दर्शनात् भगवत् सदृशः भवान् विश्वामित्रः, धन्योऽस्मि, अनुग्रहीतोऽस्मि, अनुग्रहीतोऽस्मि
यस्य मे मुनिपुङ्गवा यस्य यज्ञोपसदनं मम यज्ञोपसदनं ब्रह्मन् प्राप्तोऽसि भवान् यज्ञोपसदनं मम यज्ञोपसदनं प्राप्तः अस्सि किल मुनिभिः सह इति अहमिदानीं धन्योऽस्मि अनुगृहीतोऽस्मि इति वदति। द्वादशाहं तु ब्रह्मर्षे दीक्षाम् आहुः मनीषिणः ततः भागार्थिनः देवान् द्रष्टुमर्हसि कौशिका। इदानीं 12 दिनानि ते वदन्ति हे ब्रह्मर्षे दीक्षाम् आहुः मनीषिणः। एते सर्वे यज्ञ पूजा ये कुर्वन्ति ते किं वदन्ति 12 दिनानि अनन्तरं देवाः अत्र आगच्छन्ति। किमर्थं यज्ञभाग अर्थिनः यज्ञे ये यं देवाय दत्तं भवति तं स्वीकर्तुं देवाः तत्र आगच्छन्ति इति। इत्युक्त्वा मुनिशार्दूलं प्रहृष्टवचनस्तदा सन्तोषेण वदति यज्ञसमापनं केवलं 12 दिनानि तत्र देवाः आगच्छन्ति भागं स्वीकरिष्यन्ति तत्र भवान् अपि द्रष्टुं शक्नुवन्ति इति सन्तोषेण वदति। पुनः तं परिपप्रच्छ प्राञ्जलिः प्रयतो नृपः। प्रयतो इत्युक्ते इन्द्रियनिग्रहेण मनोनिग्रहेण पुनः तं परिपृच्छति प्राञ्जलिः अञ्जलि कृत्वा। एतत् समापयामः 5 निमिषे एव भवति। किं पृच्छति परिपृच्छति किं प्राञ्जलिः नृपः इत्युक्ते इमौ कुमारौ भद्रं ते। पुनः यथा सुन्दरप्रश्नः भवति किल इमौ कुमारौ भद्रं ते देवतुल्यपराक्रमौ। दृष्ट्वा जनकमहाराजः अपि दृष्ट्वा रामलक्ष्मणौ आश्चर्यं प्राप्नोति। इमौ कुमारौ भद्रं ते मङ्गलं भवतु ते देवतुल्यपराक्रमौ गजतुल्यगति वीरौ। पूर्वं किमासीत् गजसिंहगति वीरौ शार्दूलवृषभोपमौ पूर्वमपि आसीत् एतत् सर्वं सुन्दरम्। अश्विनौ इव रूपेण इत्युक्ते अतिसुन्दररूपिणौ द्वौ समुपस्थित यौवनौ। एतत् जानन्ति भवन्तः सर्वे। यदृच्छया इव गां प्राप्तौ यदृच्छया इव भूमिं प्राप्तौ देवलोकात् इव अमरौ देवौ इव कथं पद्भ्याम् इह प्राप्तौ किमर्थं कस्य वामने वरायुधधरौ वीरौ कस्य पुत्रौ महामुने भूषयन्तौ इमं देशम् अलङ्कारयतः कथं चन्द्रसूर्यौ इव आकाशम् अम्बरं यथा परस्परस्य सदृशौ। कथं सदृशौ परस्परः प्रमाण इंगित चेष्टितैः। जानन्ति किल भवन्तः सर्वे। काकपक्षधरौ वीरौ एतदपि सुन्दरवर्णनं। श्रोतुमिच्छामि तत्त्वतः तस्य इत्युक्ते जनकस्य तद्वचनं श्रुत्वा जनकस्य महात्मनः निवेदयति अमेयात्मा विश्वामित्रः अमेयात्मा पुत्रौ दशरथस्य तौ इति निवेदयति। सिद्धाश्रमनिवासं च निवेदयति राक्षसानां वधम् अपि निवेदयति। तथा तत्र आगमनम् अव्यग्रं विशालायाश्च दर्शनं विशालापुरी दर्शनमपि निवेदयति। एतत् सर्वं निवेदयति दशरथाय क्षम्यतां जनकाय। कः विश्वामित्रः निवेदयति सर्वं। तत्र आगमनम् अव्यग्रम् इत्युक्ते शान्तचित्तम् अव्यग्रम् इत्युक्ते शान्तचित्तम्। अहल्या दर्शनं तदपि निवेदयति। गौतमेन पुनः समागमं रामस्य मेलनम् अपि वदति। इत्युक्ते सामान्यः नास्ति स्वयं भगवान् रामः। एतदेव तेषाम् आनन्दः भवति। यदा उत्तमजनः अस्माकं समीपे अस्माकं समक्षे भवति तदा आनन्दः कथं भवति इति वक्तुं न शक्नुमः।
तदेव अत्र अस्ति। प्रथमतः विश्वामित्रः एव उत्तमोत्तमजनः, तस्य आगमनेनैव आनन्दः भवति। पुनः विश्वामित्रस्य आनन्दः कथं भवति इत्युक्ते रामस्य आगमनेन भवति। महाधनुषि महाधनुषि जिज्ञासां कर्तुम् आगमनं तथा। किमर्थम् अत्र मिथिलाम् आगच्छति रामः इत्युक्ते अत्र रुद्रस्य महाधनुः अस्ति किल, तत्र जिज्ञासमाना रामः इति अर्थः। जिज्ञासां कर्तुम् आगमनं तथापि वदति, सर्वं निवेदयति। कुतः, किमर्थम्, अत्र किमर्थम्, एतत् सर्वम् इति अर्थः। पश्यतु, सुन्दरम् एतत् पदम्। एतत् सर्वं महातेजा विश्वामित्रः जनकाय महात्मने निवेद्य विरराम। अथ विरराम विश्वामित्रः महामुनिः। 50 सर्गः। ॐ मङ्गलश्लोकं वदामि इदानीं सर्वे मिलित्वा। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। आगामी वर्गे विश्वामित्र वसिष्ठसंवादः भवति, तयोः युद्धमपि भवति। बहु पुराणात् पुराणमस्ति तत्, बहु उत्तममस्ति तत् कथा। अस्तु, तावत्। नमो नमः, शुभदिनं। धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः। विवेक महोदय, वदतु महोदय। क्षणं।